श्री विष्णु सहस्रनाम स्तोत्रम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरधवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायनुवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुः जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मघ्नं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यवपितः यतः सर्वाणि भूतानि भविन्त्यादि युगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषीर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतां सुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णो दिव्यसहस्रनाम स्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां सुद्भवो भानुरिति बीजं देवकी नन्दनस्रष्टेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः। शङ्खबृन्नन्धकी चक्रीति कीलकं सारङ्गधन्वागदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामा सामगसामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे
श्रीसहस्रनाम विनियोगः। ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिविलसित सैकते मौक्तिकानाम् माला क्लुप्तासनस्थः स्फटिकमणिनिभै मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैः मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिः मुकुन्दः भूपादौ यस्य नाभिः वियदसुरनिलः चन्द्रसूर्यौ च नेत्रे कर्णावासाः शिरोद्यौः मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। श्रीविष्णु सहस्रनाम स्तोत्र पारायणम्। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमां गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थाणुः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतात्रिककुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमः अनुत्तमो दुराधर्षः कृतघ्नः कृति आत्मवान् सुरेशचरणं विद्यरेता प्रजापतः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरंशितः वृषा कपिलमेयात्मा सर्वयोगविनिस्मृतः वसुर्वसुमनः सत्यः समात्मा सम्यक् समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिषु चिश्रवाः अमृतस्याश्रितस्ताणुः वरारोः महातपाः सर्वगा सर्वविद्वानुः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुरागच्छ
सो धर्माध्यक्षकृताक्तः चतुरात्मा चतुर्व्यूहः चतुर्धंश चतुर्भुजः राजिष्णु भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विस्मयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघस्य सुपूजितः अतीन्द्रः सङ्ग्रहः स्तब्धो जितात्मानेमोक्तः वेद्यो वैद्यतथा योगी वीरः माधवो मनुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महासिद्धिर्महानिधिः अनिर्देशवपुष्टिमान् अमेयात्मा महासिद्धि अनिश्वासो महीभक्ता श्रीनिवासा सदा गतिः अनिरुद्धस्थिरानन्दो गोविन्दो गोविदाम्पतिः अनिर्सिद्धमनोहन्तः सुवर्णो भुजगोत्तमः हिरण्यनाभन्त्यपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः दण्डाता सन्धिमास्तिरः अजो दुर्दर्शनः शास्तः विश्रुतात्मा शिवारिः गुरुर्गुरुतमो नाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदाररीत् अग्रणीर्प्राणली सीमा न्यायो नेकादमीरणः सहस्रमूर्धा विश्रात्मा सहस्राक्ष सहस्रपात् आवर्तनो निभृतात्मा संवृतः सम्प्रमर्दनः अहं संवर्तको वह्निः अविलोधरनीतरः सुप्रसादः प्रसन्नात्मा विश्वभुक्तिभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टवृत्तिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिरसिद्धिसाधनः वृषाहि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसितो वसुः नैकरूपो बृहद्रूपः दिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः बुद्धः स्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करस्तुतिः अमृतां सुद्धवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावत्तो नैकमायो महाजनः अदृश्यो व्यक्तरूपश्च सहस्रविधमन्तजित् इष्टो विशिष्टविष्टेष्टः सुखं वीर्याहुतो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अर्चितः प्रतितः प्राणः प्राणदो वासवानुषः अपारं विधिरधिष्ठानः मुक्मप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धधरो विष्णो वरदो वायुवाहनः वासुदेवो बृहत्तानुः आदिदेवः पुरन्दरः अशोकस्तावनस्तावः शूरः सौरिज्जनेश्वरः अनुकूलस्य तावत्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षि बुद्धो बुद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवाञ्छमितिञ्जयः वीक्षरो रोहितो माघो हेतुर्धामोदरः सः महीधरो महाभागो वेगवानुमितासनः उद्भवः क्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धि परमः स्पष्टः तुष्टः पुष्टः सुवेक्षणः रामो विरजो मार्गो नेयो वयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवाकृतिः हिरण्यगर्भशत्रुघ्नो यातो वायुरथोक्षितः
ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानो प्रमाणं बीजमव्ययम् अत्तो नष्टो महाकोशो महाभोगो महान्तनः अनिर्विण्णस्तविष्टो भूधर्मयोगो महामकः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहः यज्ञयुज्यो महेज्यश्चाकृतिः सत्रं ततां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतो मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापरः स्वगतो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मे सरसत्परमक्षरम् अविद्याता चास्यां च विधाता कृतलक्षणः गवस्तिनेमि सत्त्वत्स्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपते गोप्ता विधानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको मृतपः सोमः पुरुजित् पुरुषत्तमः विनयोजय सत्यसन्धो दासार्हः सात्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिसयोऽन्तकः अजो महर्षः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्यः कृतघ्नो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः कृशेन ककनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः वर्णो वर्णो वृक्षः पुष्कराक्षो महामनः भगवान् भगः वन्दे वनमाली हरान्धः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसप्तमः सुधन्वा कण्डपरिसुः दारुणो द्रविणाप्रदः दिवि दृक्सर्ववृत्यासो वाचस्पतिरयो निजः सामा निर्वाणं भेषजं विशत् संन्यासकृच्छमर्तान्तो निष्ठा शान्तिः परायणं शुभाङ्गस्शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संचेत्ताक्षणमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरस्ययः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः सदानन्दो नन्दिज्योतिर्गणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्न सर्वतश्चक्षुरणीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिः विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरः सौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशवपुर्विष्णुः वीरो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मविवर्तनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोदयः महाक्रतुर्महायज्ञः महायज्ञो महाहविः स्तव्यस्तव प्रियः स्तोत्रम् स्तुतः स्तोतारणप्रियः पूर्णः पूरयुतः पुण्यः पुण्यकीर्तिरनामयः
मनोजवतीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना कविः सत्कृतिः सत्ता तद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः तन्निवासस्तुयामनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पधोदृप्तो दुग्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः सदाननः एको नैकस्तवः किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गली वीरः विषमणशून्यो धृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकजोत सुमेधामेधजोदन्यः सत्यमेधाधराधरः तेजो गृहोऽतिथिधरः सर्वशस्त्रभृतामरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपाद समावतो निवृत्तात्मा दुर्जयो दिरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुराविहा शुभाङ्गो लोकपालनः श्रितं तु तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सिंहो रत्ननाभस्य लोचनः अर्को वाजसने शून्ये जयन्तः सर्वविच्छये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महादत्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः अर्चन्यः पावनो निरः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित्सत्कृतापन्नः न्यग्रोतो दुर्मरो स्वत्ता चाणूरान्ध्रनिषूदनः सहस्राचिः सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अनुस्पृशः स्थूलो गुणगृह्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्ध्वंसोऽवन्तवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमश्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो धमयुतातमः अपराजितः सर्वसहो नियन्ता नियमो तत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्बोधः प्रियकृत्प्रीतिवर्धनः विहाय सगतः ज्योतिः सुरुचिर्हृतविद्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखधो नैकजोऽग्रजः अनिर्विण्णस्तधामर्षि लोकाधिष्ठानमद्भुतः सनातनमः कपिलः कपिलव्ययः स्वस्ति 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 भुक् स्वस्ति दक्षिणः अरुद्रः कुण्डलीचक्री विक्रम्योर्चितसाधनः शब्दातिरशब्दसहः शिशिरः सर्वरीकरः अक्रूरपेतलो दक्षो दक्षिणक्षमिणाम्बरः बिभ्रत्तमः वीतवयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तः सिंहो जितमन्योद्भयापहः चतुरस्रो गभीरात्मा पीडितो व्याधितो सः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहाता प्रजागरः ऊर्ध्वगः सत्पथाचारः
प्राणदः प्रणवापणः प्रमाणं प्राणनिलयः प्राणधृक्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिदः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्निः यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यम् अन्नमन्नादयेव च आत्मयोनिः स्वयं जातो वैखानः सामगायिनः देवकीनन्दनः स्रष्टा क्षिति स पापनाशनः शङ्खबृन्दन्दके चक्रे सारङ्गधन्वागदाधरः रताङ्गपाणिरक्षोभ्यः सर्वप्रहलायुधः शङ्खबृन्दन्दके चक्रे सारङ्गधन्वागदाधरः रताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदिसाङ्गी शङ्की चक्री च नन्दिके श्रीमन्नारायणो विष्णुः वासुदेवोऽभिरक्षतु वनमाली गदिसाङ्गी शङ्की चक्री च नन्दके श्रीमन्नारायणो विष्णुः वासुदेवोऽभिरक्षतु फलश्रुतिः इदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं यदिदं शृणुयात् नित्यं यश्चापि परिकीर्तनयेत् नाशुभं प्राप्नुयात् किञ्चित् सा सोमुच्चेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्योधनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्मम् अर्थार्थे चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थे चाप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तत्कथमानवः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यः स प्राप्नोति विपुलं ध्याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्वितीमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येदभीतत्वो मुच्येदापन्न आपदः दुर्गाण्यतितरस्यासु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् वासुदेवभक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येदात्मसु कक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्च चन्द्रार्कनक्षत्रं खं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वसे वर्तते तं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकार्यापुः क्षेत्रं क्षेत्रज्ञमेव च सर्वागमानमाचारः प्रथमं वक्तव्यते आचारप्रभवो धर्मो धर्मस्य प्रभुरचितः ऋषयः पितरो देवाः महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सत्यं विज्ञात् पिलिपादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनाय एको विष्णुर्महद्भूतं
पृथग्भूतान्यनेकशः त्रीन् लोकान्यास्य भूतात्मा भुङ्क्ते विश्वबुद्वयः इमं तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्यैश्चेत् पुरुषः श्रेयः प्राप्तुं दुःखानि च विश्वेश्वरमयं देवं जगतः ब्रह्मव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभशिरोत्तम भक्तानामनुरक्तानां दाता भवजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयो नमः व्यास उवाच वासुदेवस्य वासितं ते भुवनत्रयम् सर्वभूतनिवासोऽपि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नमः इति पार्वत्युवाच केनोपायेन लग्नादिष्टो नाम सहस्रकम् पठ्यते पण्डितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानने ॐ नमः इति ब्रह्मोवाचः नमोऽस्त्वन्ताय सहस्रमूर्तये सहस्रदाक्षि तिरोर्बाहवे सहस्रनाम्ने पुरुषाय सात्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिण ॐ नमः इति सञ्जय उवाच यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिः ध्रुवानीतिः मतिर्ममः श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताविशनास्तिधरा सविताः घोरेषु च व्याधिषु वर्तमानः सङ्कीर्त्य नारायणं सप्तमाभ्यम् विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि इति श्रीमहाभारते शतसहस्रिकायां वैयासिक्याम् अनुशासनकपर्विणे मोक्षधर्मे श्रीभीष्मयुधिष्ठिरसंवादे श्रीविष्णुः दिव्यसहस्रनामस्तोत्रं नाम एकोनपञ्चाशदधिकद्विशततमोऽध्यायः सम्पूर्णम् सर्वं श्रीनारायणार्पणमस्तु।